वाण्याय च नमो वन्याय च कक्ष्याय च नमो कृष्णवे च प्रभृशाय च नमो दूराय च प्रहिताय च नमो निषङ्गिने देशुधिमते च नमस्तीक्ष्णे शवेचायुधे च नमस्वायुधाय च सुधन्वने च नमस्कृत्याय च मध्याय च नमः काट्याय च दीप्याय च नमः सूर्याय च समस्याय च नमो नाट्याय च वैशन्ताय च नमः पूज्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे वधाय च दूरे वधाय च नमः हन्ते च हनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय नमस्कराय च नमः शिवाय शिवधराय च नमस्तीर्थ्याय च पूर्याय किगोशिलाय च क्षयनाय च नमः कपर्दिने च पुरस्तये च नमः गोष्ठ्याय च गृह्याय च नमस्तल्याय च गेह्याय च नमः काट्याय च वरेष्ठाय च नमो हरय्याय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोक्याय च लक्ष्याय च नमः ऊर्याय सूर्याय च नमः पद्याय च वर्णशित्याय च नमो पगुरमाणाय चाभिघ्रते च नमः आख्यदते च रक्षदते च नमो वक्यधिकेभ्यो देवानां हृदयेभ्यो नमो विच्छीनकेभ्यो नमो विचिन्वक्येभ्यो नमः आनिर्वहतेभ्यो नमः आमीवक्येभ्यः ग्रामे अन्धस्पदे दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माधेर्मारोमो येषां किञ्चनामवतो या ते रत्र शिवा तनोः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी प्रजातो मृडदीवसे इमानो रुद्राय तमसे गवर्धिने